षट् मानसिकविकासः आनन्दानुभूतिः रसानुभूतिश्च संस्कृताध्यापनस्य महत्त्वं शब्दार्थचमत्कृतश्लोकानां गद्यखण्डानां च आनन्दानुभूतिसम्पादनम् गद्यपद्येषु वाच्यतया व्यङ्ग्यतया विद्यमानस्य भावग्रहणे आनन्दानुभूतिसम्पादनम् रमणीयश्लोकानां गद्यखण्डानां च कण्ठस्थीकरणम् रमणीयसुभाषितसूक्तिः लोकोक्तिः प्रहेलिकानां कण्ठे कृत्वा सन्दर्भानुरूपं प्रयोगकरणम् कवितारचनासु रसभेदज्ञानम् पाठ्यांशेषु तन्मयत्वसम्पादनम् अलङ्कारविशिष्टताग्रहणं ध्वनिज्ञानसम्पादनं शैलीभेदं प्रदर्श्य रसपरिवर्तनं मनोविनोदस्य अपि उत्तमं साधनं वर्तते। संस्कृते काव्यसाहित्यं सुभाषितानि सूक्तयः हास्यकथाः इत्यादीनां सर्वेषां भण्डारगारं संस्कृते विद्यमानं वर्तते। येन अध्ययनेन सह पर्याप्तं मनोरञ्जनम् अपि भवितुं शक्यते। यथा नीतिकार कथ्यते काव्यशास्त्रविनोदेन कालो गच्छति धीमतां व्यसनेन च मूर्खाणां निद्रया कलहेन वा बुद्धिमान् जनानां समय संस्कृतकाव्यशास्त्रद्वारा मनोरञ्जनं कृत्वा व्यतीतो भवते तथा मूर्खजनाः स्वकालं व्यसने निद्रयां कलहे च व्यतीतः कुर्वन्ते। हितोपदेशः पञ्चतन्त्रम् इत्यादि ग्रन्थानां कथामाध्यमेन अध्ययनेन सह मनोरञ्जनमपि भवते। अतः आधुनिकभारते अपि मानसिकविकासः आनन्दानुभूतिः रसानुभूतिसंवर्धनाय संस्कृताध्यापनस्यावश्यकता। सप्त आत्मानुशासन संस्थापनार्थ संस्कृताध्यापनस्य महत्त्वं यदि छात्राणाम् अधिकं स्वतन्त्रता प्रदीयते चेत् ते अध्यापकानां शिरांस्युपविश्य अननुशासनरताः भवेयुरिति। कक्षायां नियन्त्रिभावेन सैनिकानुशासनं दण्डनात्मकम् अनुशासनं वा स्थापयामः तर्हि छात्राः भीरवः संशयग्रस्ताश्च भवेयुः। अतः आत्मानुशासनं स्थापनीयम्। शिक्षणे सामर्थ्यम् असाधारणपाण्डित्यम् उत्तमव्यक्तित्वम् आदर्शचरितम् इत्यादीनां गुणानां माध्यमेन कक्षायाम् आत्मानुशासनं स्थापनीयम्। ईदृशमनुशासनम् उत्तमोत्तमम् नियमानाम् अधिकाराणां प्रति आज्ञाकारिता एव अनुशासनम्। आङ्ग्ले शब्दस्य उत्पत्तिः शब्दतः भवते यस्यार्थः वर्तते छात्रः शिष्यः शिक्षकस्यानुगामी वा। यदि व्यवस्था साधनमस्ति तर्हि अनुशासनं साध्यमस्ति। शासनस्यानुकरणमेव अनुशासनम्। सम्यक् शिक्षणमेव छात्रेषु आत्मविश्वासं संवर्धयते। आत्मविश्वासेन आत्मानुशासनं दृढीभवते। अतः आधुनिकभारते आत्मानुशासनसंवर्धनार्थं संस्कृताध्यापनस्य महत्त्वं वर्तते। अष्ट वैज्ञानिकभाषारूपे संस्कृताध्यापनस्य महत्त्वं। वैज्ञानिकाश्च कपिलः कणादः सुश्रुतस्तथा चरको भास्कराचार्यो वराहमिहिरः सुधीः नागार्जुनो भरद्वाजः आर्यभटो वसुर्बुधः ध्येयो वेङ्कटरामश्च वैज्ञा रामानुजादयः। संस्कृतसाहित्ये भौतिकविज्ञानस्य प्रवर्तकः ऋपविरः कणादः आसीत्। रसायनशास्त्रस्य वर्णनमपि संस्कृतसाहित्ये वर्तते। नागार्जुनेन रसरत्नाकर इत्यस्मिन् ग्रन्थे गन्धकस्य शोधनविधेः वर्णनं कृतमस्ति। आयुर्वेदशास्त्रे विभिन्नौषधीनां प्रयोगस्य वर्णनं लभ्यते। कौटिल्यस्यार्थशास्त्रं राजनीत्याः प्रमुखः ग्रन्थो वर्तते। संस्कृतसाहित्ये विभिन्नानां यन्त्राणां प्रयोगो समुपलभ्यते। कौटिल्यस्य यन्त्राणां वर्णनं लभ्यते। रामस्य पुष्पकविमानस्य वर्णनमपि रामायणे प्राप्यते। भारद्वाजेन सर्वस्य नामकरचना विरचिता या च भौतिकविज्ञानस्य एका रचना वर्तते। सङ्गणकयन्त्रम् एवं गतिशीलोपकरणमस्ति येन केषुचित् निमेषु गणनाः गणितीयप्रक्रियाश्च कर्तुं शक्यते। अतएव सङ्गणकयन्त्रं नियमानाम् अनुसरणकर्ता कथ्यते। एतस्या ज्ञानसञ्चारविधिक्रान्तेः कश्चनान्तरङ्गः सम्बन्धः संस्कृतसह सहसैव समुपलभ्यते यदा अमरीकीयेन वैज्ञानिकेन नासा स्थले कार्यरतेन रिक ब्रिक्स इत्याख्येन समुद्घोषितं यत् संस्कृतभाषा खलु विश्वभाषासु कम्प्यूटर् विधेः कृते चेते। उपसंहारः संस्कृतभाषा वैज्ञानिकभाषा वर्तते। संस्कृतस्य व्याकरणं मनोवैज्ञानिकं विश्वप्रसिद्धञ्च वर्तते। मस्तिष्कयन्त्रस्य कृते बहुपयोगी अनुकूला च वर्तते। ज्ञानं विज्ञानं समाजशास्त्रं दर्शनं चिकित्साशास्त्रं गणितं ज्योतिषम् इत्यादयः सर्वे सामाजिकाः राजनैतिकाः वैज्ञानिकाः ग्रन्थाः संस्कृतभाषायां सन्ति। अस्माकं जीवने जन्मतः मृत्युपर्यन्तं षोडश संस्काराः संस्कृतभाषायामेव सम्पन्नो भवन्ति। विद्वान् सर्वत्र पूज्यते। विद्वांसः एव चक्षुष्मन्तः प्रकीर्तिताः। विद्याविहीनः पशुः। अध्ययनेन कार्यानुभवेन च ज्ञानानुभवं प्राप्यते। ज्ञानानुभवसंवर्धनार्थम् आधुनिकभारते संस्कृताध्यापनस्य महत्त्वम् अत्यधिकं वर्तते। आदर्शव्यक्तित्वं चरितम् आत्मानुशासनम् अनुभूतिं ज्ञानार्थं
भारतीय भाषा संरक्षणार्थं राष्ट्रीय अन्ताराष्ट्रीय ऐक्यता संवर्धनार्थ सर्वकल्याणार्थं परोपकारार्थं संस्कृति संरक्षणार्थं च संस्कृताध्यापनमावश्यकमुपयोगिञ्च वर्तते आधुनिकभारते। 6. संस्कृतशिक्षणस्य समस्या। 7. शिशवः प्रधानतया अनुकरणशीला भवन्ति। मातृभाषां विना अन्यां यां कामपि भाषां प्रायः अनुकरणेनैव शिक्षन्ते। संस्कृतभाषाशिक्षणस्य परमं प्रयोजनं भावग्रहण भावव्यक्तीकरणं वर्तन्ते। संस्कृतमाध्यमेन संस्कृतशिक्षणम् एकमात्रः उपायो मार्गो वा वर्तते संस्कृतशिक्षणस्य समस्या समाधानाय। संस्कृतशिक्षणस्य उत्तरदायित्वं सुमहदस्ते। इदानीं प्रायः सर्वाः भाषाः अनुवादपद्धत्या अध्याप्यन्ते। अनुवादपद्धत्या अध्याप्यते। संस्कृतशिक्षणावसरे संस्कृतशिक्षकाणां समक्षम् अद्य बहूनि काठिन्यानि सन्ति। यथा प्रमुखाः समस्याः। 1. 2. कुशलप्रशिक्षित अध्यापकानाम् अभावः। 3. संस्कृतपाठशालासु विद्यालयेषु च दृश्यश्रव्योपकरणानाम् अभावो दृश्यते। 4. प्रशिक्षणमहाविद्यालयेषु आधुनिकतमानाम् उपकरणानां। 5. संस्कृतपाठ्यक्रमेषु वैज्ञानिकता दृष्ट्या परिष्कारः। 6. अभिभावकाः संस्कृतविषयं प्रति उदासीनता। 7. संस्कृतपत्रपत्रिकाणाम् अभावो अस्ति। 8. नीविकोपार्जनस्य समस्या प्रमुखाः। 9. अनिवार्यसंस्कृतभाषाशिक्षणस्याभावः। 1. सर्वकाराणां संस्कृतविषयं प्रति उदासीनता। 1. संस्कृतमाध्यमेन संस्कृतशिक्षणस्याभावः। ज. संस्कृताध्यापकः। 8. मानवस्य युक्तायुक्तविवेचनं ज्ञानम् आवश्यकम्। अहिंसा, सत्यम्, अक्रोधः, त्यागः, शान्तिः, क्षमा, तेजः, धैर्यम् इत्यादि गुणाः प्रत्येकमानवस्य कृते आवश्यकम्। अधोलक्षितानि वृत्तिसम्बन्धानि तानि यथा। 1. स्वीयाध्यापकपदे गौरवप्रदर्शनम्। 2. अध्याप्यमानविषयेषु निपुणता। 3. सहनशीलता। 4. बोधने सामर्थ्यम्। 5. समभावः। 6. अनुशासनप्रियः। 7. समयस्फूर्तिः। 8. आत्मसम्मानम्। 9. अहंभाववर्जनम्। 1. परोपकारभावयुक्तः। 1. अध्ययनासक्तिः। 1. समीचीना विमर्शशक्तिः। 1. छात्रेषु तादात्म्यभावः। 1. सदाचरणशीलता। प्रज्वलन एको दीपः सामान्यविषयपरिज्ञानेन साकं प्रतिविषये च समुचितं ज्ञानमपि अध्यापकस्य भूषणं वर्तते। बोधनसमये प्राचीनशिक्षणविधयः, आधुनिकशिक्षणविधयः एतयोः समन्वयं कृत्वा बोधनीयम्। छात्राणां शारीरिकविकासं, मानसिक अभिवृद्धिं, बुद्धिं, व्यक्तित्वं, वैयक्तिकभेदांश्च विज्ञाय तदनुगुणम् अध्यापनीयम्। अयं निजः, अयं परः इति भावना कदापि न प्रदर्शनीया। परोपकारार्थमिदं शरीरम्। स्वभाव एवैष परोपकारिणां। परोपकारः पुण्याय पापाय परपीडनं, स्वाध्यायान्मा प्रमद इत्यादि अनुकरणीयम्। अर्थात् विषयाणां पुनरावर्तनं, स्वाध्यायः आजीवनं करणीयः। संस्कृतसाहित्याध्यापनसमये कुलं, मतं, वर्णम् इत्यादिकं संकुचितभावना त्याज्या। समीचीनं विमर्शनं करणीयम्। संस्कृताध्यापकेषु सौहार्द्रता आवश्यकी। वस्तुतः संस्कृतभाषा, आस्तिक्यभावना अनयोर्मध्ये अन्तरमेव नास्ति। भारतीयसंस्कृतेः प्रसारणं संस्कृताध्यापकस्य प्रमुखकर्तव्यम् अस्ति। संस्कृताध्यापकेन संस्कृतछात्रसङ्ख्या वर्धने प्रयत्नो विधेयः। तदर्थं छात्राणाम् आत्मसात्करणमावश्यकम्। कामः, क्रोधस्तथा लोभः तस्मादेतत् त्रयं त्यजेत्। सत्यं वद, धर्मं चर। सङ्गे शक्तिः कलौ युगे। उद्यमेन हि सिद्ध्यन्ते कार्याणि न मनोरथैः। उपरिनिर्दिश्यानि सर्वाणि लक्षणानि संस्कृताध्यापकाय आवश्यकानि। एतेषाम् आत्मसात्करणेन संस्कृतभाषायाः प्रसारः, प्रचारश्च अधिकः सम्भवति। अध्यापकानां जीवनमपि भव्यं भवेत्। देशस्य प्रगतिः अपि शीघ्रगत्या भवेत्।